नारायणकवं सच्चिदानन्दरूपाय विश्वोद्भत्याति हेतवे ताबत्रय श्रीकृष्णाय वयं नमः सच्चिदानन्तरूपाय विश्वोद्भत्यातिहेतवे ताबत्रयविनाशाय श्रीकृष्णाय वयं नमः राजोवाच यया गुप्तसहस्राक्षः सवाहान् रिभुसैनिकान्निव विनिर्जित्य त्रैलोग्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ददायिनशत्रुं येन जयन्मृते श्रीशुगोवाच मृतप्रोहितदश्वाष्ट्रो महेन्द्राय अनुब्रजते नारायणाख्यं वर्माह तदिहैगमनाश्रुणो विश्वरूपचौदाङ्ग्रिवाणी आचम्य स पवित्र उदङ्मुगगं कृदस्वाङ्गकरण्यासो मन्त्राभ्यां व्याघ्रदशुचिः वर्म सन्नगयेद्भयागते पादयोर्जानुनोरुभो उदरे हृत्य रोदसी मुगे शिरस्यानुपूर्व्यात् ओङ्काराधीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमतापि वा करण्यासं तदकुर्याद् द्वादशाक्षर विद्यया प्रणवादीयकारान्तम् अङ्गुल्यङ्गुष्टबर्वसु न्यसेद् हृदय ओङ्कारं विकारमनुमूर्तनी षकारां तु भ्रुवोर्मध्ये नकारं शिकया बेकारं नेत्रयोर्युञ्ज्यान् नकारां सर्वसन्तिषु मकारम् अस्त्रम् उद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं पडन्तं तद् सर्वदीक्षो विनिर्दिशेत् ॐ नमो विष्णवे न इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तभो मूर्तिम् इमं मन्त्रमुदाहरेत् ॐ हरिर्विदत्यान् मम सर्वरक्षां न्यस्ताङ्ग्रिपद्मपदकेन्द्रभृष्टे दरारिछर्मासि कदेषु चाबभाषान् तदा नो जलेषु मां रक्षतु मत्स्य मूर्तिः वरुणस्य भाषात् स्थलेषु मायावडुवामनो अवतु विश्वरूपः दुर्गेष्वडव्याचिमुखादिषु प्रभुः वायां नृसिंहोऽसुरयूदबारिः विमुञ्चदो यस्य महाटहासं दिशे विनो दुर्यपदं च गर्भाः रक्षत्वसौ वराहः रामो त्रिकूटेष्व विप्रवासे स लक्ष्मणो व्यात् परदाक्रजस्मात् मामुक्रधर्मात् अखिलात् प्रमातात् नारायणः पादुनरत्सहासात् तस्सत् स्वयोगात् अधयोगनाथः पायाद्गुणेश सनत्कुमारो अवतु कामदेवात् हयः शीर्षा मां परिदेव हेलनात् देवर्षि वर्ष्य पुरुषाचनान्तरात् कूर्मो हरिर्मां निरया दशेषात् दन्वन्त्रि भगवान् पाद्वद्याद्वदन् पया तृषभो निर्जितात्मा यच्च अहीन्द्रः त्वयि बायनो भगवान् अप्रबोधात् भूस्तस्तु भाखण्डगणात् प्रमादात् कल कले कालमलात् प्रभातु धर्माणा वोर्कृतावधारः मां केशवो कथया प्रार्थरव्यात् गोविन्द आशङ्कतमवात वेणुः नारायणब्राह्ण उदात्त शक्तिः मत्यन्दिने विष्णु अरीन्द्रवाणीः देवो ब्राह्णे मधुहोऽक्रदण् सायं धृधामावधु माधवो मां दोषे गृहीशे उदात्तरात्रे निषीदगोवधू पद्मनाभः श्रीवत्सदा माभररात्रयीशः प्रत्यूषयीशो तामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युकान्तानलदिग्मनेमि प्रमत्सम्बन्धाद्भगवत्प्रयुक्तम् दन्द त्रि दन्दक्त्रिसंयमाशु कक्षं यदा वादगसोपुदाशः गदेश निष्पर्शनविष्पुलिङ्गे निष्पिण्डि निष्पण्डियजिदप्रयासि कुष्माण्डवैनायकयक्षराक्षसो भूदग्रहां चूर्ण चूर्णयारिन् त्वं व्यादुदान प्रमत प्रमेत मातृ पिशाच बिभ्रग्रगघोरदृष्टिं तरेन्द्र कृष्णपूरितो भीमत्स्वनेरिर्हृदयानि खम्बयन् त्वं दिग्मधरासि वारिसैन्यम् ईशप्रयुक्तो मम चिन्ति चिन्ति शक्षुं षिशर्मषदछन्द्रचादय द्विषामघोणां हरभाभचक्षुषां यन्नो भयं ग्रहभ्यो भूत् केदुभ्यो नृपय एव च भूदभ्यो एव वा सर्वाणि एतानि नाम भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सत्यक येन श्रेयप्रदीपकाः गरुडो भगवान् सोऽस्त्रगतो भन्दोमयप्रभुः रक्षस्वेश अशेषकृत्येभ्यो विश्वक्सेन स्वनामभि सर्वो बदोभ्यो हरेर्नाम रूपया आयुतानि नः बुधीन्द्रियं मनप्राणान् बान्धुभार्षदभूषणां यथा हि भगवानेव वस्तुतः सद अर्चयत् सत्येन अनेन सर्वे यान्तु नाशमुद्ब्रवाहा यथैकामान्युभावानं विकल्परहितस्वयं भूषणायुतलिङ्काख्या तत्ते शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पादु नदा सर्व नदा सदा सर्वत्र सर्वकः विदीक्षो दिक्षुर्द्वमन्त समन्तात् अन्धर्बगिर्भगवान् नारसिंहः प्राभागयन् लोकभयं स्वनेन स्वदेजसाग्रस्तसमस्तदेजाः भगवन् यज्ञमाख्यातं वर्मनारायणात्मकं विजेयशी अञ्जसायेन तं शितो सूरयुधवान् ये दत्तारय नामस्तु यं यं पक्षति चक्षुषा पदभा सम्पृशेत् सत्यः सात्त्वसात्समिमुच्यते न कुतचिद्भयं तस्य विद्यां धारयदो भवेत् राजदस्यो ग्रहादिव्यो व्यक्रादिभ्यच्च इमां इमां पुरा कच्छेत् कौशिको दारयन्त्युजः योगधारणया जगौ समरुदन्वणी तस्यो बरिविमानेन गन्धर्वपदिरे गता ययौचित्रदस्त्रीभिः मृदो यत्र द्विचक्षयः गगन्नान्यपदत्सत्यः स विमानो ह्यवाक्षिराः स बालकिल्यवचना विस्मितः प्राचस्य प्राची सरस्वत्यां स्नात्वा धामस्वमन्भगात् श्रीशुग उवाच ययि तं शृणुयात्काले यो दारयदि चात्रुतः तं न भूतानि मुच्यते सर्वतोभयात् एतां विद्यामधिगतो विश्वरूपाचदक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृदे सुरान् इदे श्रीमद्भागवते महापुराणे षष्ठस्कन्धे नारायणवर्मगदनं नाम अष्टमोऽध्यायक श्री नमः श्री नमः श्री नमः